कारुण्यभावेन रक्ष रक्ष जनार्दन जय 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 हनुमान गोसाई कृपा करो गुरुदेव की नाई जो चक्रवार पाठ कर कोई हनुमान चालीसा तुलसी साथी गौरीशा तुलसीदास सदार छेड़ की जय राम हृदय हरेरा राम लक्ष्मण जानकी संकटहरण तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन वीराजनं दर्शयामि वीराजनोके शुद्धात्मयं समर्पयामि जलेन रक्षणं समर्पयामि पुष्पाक्षरेण देववन्दनं समर्पयामि हस्तेन आत्मरक्षामि ताम्बूलं समर्पयामि हिरण्यगर्भगर्भस्थं हेमवीनं विभावसो अनन्तपुण्ये कक्ष्याष्टस्य सृजामसि मानो हि कुंसीत्यादवे लोकामश्वं पुरुषञ्जगतो अभिप्रदग्नागहि श्रियामा परिपातया रामचन्द्राय जनकराजया मनोहराय रामकाभीष्टिताय मंगलम् सीतारामचन्द्राय जनकराजया मनोहराय रामकाभीष्टिताय मंगलम् महाराजाय नमः। ओम स्वस्ति साम्राज्यं भौज्यं साराज्यं वैराज्यं परमेष्ट्यं राज्यं महाराज्यमाधिपत्यमयं संतप्रिया ईस्यात् सार्वभौमस्सार्भे परप्येषश्लोको विभीतो मल्लपरिवेष्टारो मरुत्तस्यावसन्तुहे आवीक्षस्य श्रोत्रगुहोति विष्णवे स्वाहा विज्ञान स्वाहा प्रतिष्ठायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् पुनस्सीता प्रचोदयात् दाशरथाय विद्महे उर्वेशाय धीमहि तन्नो लक्ष्मणः प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे शिवों सीता लक्ष्मण भरत शत्रुघ्नः समेत रामचन्द्र परब्रह्मणे नमः। आदाय विन्दयोः वेदोक्तमन्त्रपुष्पाञ्जलि समर्पयामि प्रदक्षिण नमस्कारान् यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे पापोऽहं वा कर्मोऽहं वा पापात्मा
ఇక్కడ దర్శనం చేసుకుని అక్షంతలు వేయాల్సిన వాళ్ళు ఇక్కడ దర్శించాలి. మిషన్ 5 నిమిషాలు అంటే మనం పనిచేసి మనం వాళ్ళు నచ్చింది మన క్యాటరింగ్ జై శ్రీరామ్